श्रीमद्रामायणे बालकांडे त्रिचत्वारिंशः सर्गः। देवदेवे गते तस्मिन् सोऽङ्गुष्ठाग्रनिपीडिताम् कृत्वा वसुमतीं राम संवत्सरमुपासत। अथ संवत्सरे पूर्णे सर्वलोक नमस्कृतः उमापतिः पशुपतिः राजानमिदमब्रवीत्। प्रीतस्तेहं नरश्रेष्ठ करिष्यामि तव प्रियं शिरसाधारयिष्यामि शैलराजसुतामहम्। ततो हैमवती ज्येष्ठा सर्वलोक नमस्कृता तदा साति महद्रूपं कृत्वा वेगं च दुस्सहम् आकाशादपतत् राम शिवे शिवशिरस्युता। अचिन्तयच्च सा देवी गंगा परमदुर्धरा विशाम्यहं हि पातालं श्रोतसा गृह्य शंकरं। तस्यावलेपनं ज्ञात्वा क्रुद्धस्तु भगवान् हरः तिरोभावयितुं बुद्धिं चक्रे त्रिनयनः तदा। सा तस्मिन् पतिता पुण्या पुण्ये रुद्रस्य मूर्धनि हिमवत्प्रतिमे राम जटामण्डलगह्वरे। सा कथञ्चिन्महीं गन्तुं नाशक्नोद्यत्नमास्थिता नैव निर्गमनं लेभे जटामण्डलमोहिता। तत्रैवाबम्भ्रमद्देवी संवत्सरगणान् बहून् तामपश्यन् पुनस्तत्र तपः परममास्थितः। अनेन तोषितश्चाभूत् अत्यर्थं रघुनन्दन विससर्ज ततो गङ्गां हरो बिन्दुसरः प्रति। तस्यां विसृज्यमानायां सप्तस्रोतांसि जग्निरे ह्लादिनी पावनी चैव नलिनी च तथा परा तिस्रः प्राचीं दिशं जग्मुः गंगा शिवजलाशुभाः। सुचक्षुश्चैव सीता च सिन्धुश्चैव महानदी तिस्रस्त्वेतादिशं जग्मुः प्रतीचीन्तु शुभोदकाः। सप्तमी चान्वगात्तासां भगीरथमथो नृपम् भगीरथोऽपि राजर्षिः दिव्यं स्यन्दनमास्थितः प्रायादग्रे महातेजाः गङ्गातं चाप्यनुव्रजत्। गगनाच्छङ्करशिरः ततो धरणिमाश्रिता व्यसर्पतजलं तत्र तीव्रशब्दपुरस्कृतम्। मत्स्यकच्छपसङ्घैश्च शिंसुमारगणैस्तदा पतद्भिः पतितैश्चान्यैः व्यरोचत वसुन्धरा। ततो देवर्षिगन्धर्वाः यक्षासिद्धगणास्तदा व्यलोकयन्तते तत्र
गगनात् गाम गताम तथा विमानैः नगराकारैः हयैः गजवरैस्तदा पारिप्लवगतैश्चापि देवतास्तत्र विष्ठिताः तदद्भुततमं लोके गंगापतनमुत्तमं दिदृक्षवो देवगणाः समीयुरमितौ जसः संपतद्भिः सुरगणैः तेषां चाभरणौ जसा शतादित्यमिवाभाति गगनं गततो यदम् शिंसुमारोरगगणैः मीनैरपि च चञ्चलैः विद्युद् भिरिव निक्षिप्तम् आकाशमभवत्तदा पाण्डरैः सलिलोत्पीडैः कीर्यमाणैः सहस्रधा शारदाभ्रैरिवाकीर्णम् गगनम् हंससंप्लवैः क्वचिद्द्रुततरं याति कुटिलं क्वचिदायतं विनतं क्वचिदुद्भूतं क्वचिद्याति शनैः शनैः सलिलेनैव सलिलं क्वचिदभ्याहतं पुनः मुहुरूर्ध्वमुखं गत्वा पपातवसुधातलम् तच्छङ्करशिरोभ्रष्टं भ्रष्टं भूमितले पुनः व्यरोचत तदातोऽयं निर्मलं गतकल्मषम् तत्र देवर्षिगन्धर्वाः वसुधातलवासिनः भवाङ्गपतितं तोऽयं पवित्रमिति पस्पृशुः शापात् प्रपतिताये च गगनाद्वसुधातलं कृत्वा तत्राभिषेकं ते बभूवुः गतकल्मषाः भूतपापाः पुनस्तेन तोयेनाथ सुभास्वता पुनराकाशमाविश्य स्वान् लोकान् प्रतिपेदिरे मुमुदे मुदितो लोकः तेन तोयेन भास्वता कृताभिषेको गङ्गायां बभूव विगतक्लमः भगीरथोऽपि राजर्षिः दिव्यं स्यन्दनमास्थितः प्रायादग्रे महातेजाः तं गङ्गा पृष्ठतोऽन्वगात् देवाः सर्षिगणाः सर्वे दैत्यदानवराक्षसाः गन्धर्वयक्षप्रवराः सकिन्नरमहोरगाः सर्वाश्चाप्सरसो राम भगीरथरथानुगां गङ्गामन्वगमन् प्रीताः सर्वे जलचराश्च ये यतो भगीरथो राजा ततो गङ्गा यशस्विनी जगामसरितां श्रेष्ठा सर्वपापविनाशिनी ततो हि यजमानस्य जह्नोरद्भुतकर्मणः गङ्गा सम्प्लावयामास यज्ञवाटं महात्मनः तस्यावलेपनं ज्ञात्वा क्रुद्धो यज्वातुराघव अपिबच्च जलं सर्वं
गंगायाः परमाद्भुतम्। ततो देवाः सगन्धर्वाः ऋषयश्च सुविस्मिताः पूजयन्ति महात्मानं जह्नुं पुरुषसत्तमम्। गंगां चापि नयन्ति स्म दुहितृत्वे महात्मनः। ततस्तुष्टो महातेजाः श्रोत्राभ्यामसृजत् पुनः तस्माज्जह्नुसुता गंगा प्रोच्यते जाह्नवीति च। जगाम च पुनर्गंगा भगीरथरथानुगा सागरं चापि संप्राप्ता सा सरित्प्रवरा तदा। रसातलमुपागच्छत् सिद्ध्यर्थं तस्य कर्मणः भगीरथोऽपि राजर्षिः गंगामादाय यत्नतः पितामहान् भस्मकृतान् अपश्यत् दीनचेतनः। अथ तद्भस्मनां राशिं गंगासलिलमुत्तमं प्लावयद्धूतपाप्मानः स्वर्गं प्राप्ताः रघूत्तमा। इति श्रीमद्रामायणे बालकाण्डे त्रिचत्वारिंशः सर्गः सम्पूर्णः।